श्रीकार्त्तिकेयकरावलम्बस्तोत्रम् ओङ्काररूपशरणाश्रयशर्वसूनो सिङ्गारवेलसकलेश्वरदीनबन्धो सन्तापनाशनसनातनशक्तिहस्त श्रीकार्तिकेय मम देहि करावलम्बम् पञ्चाद्रिवाससहजासुरसैन्यनाथ पञ्चामृत प्रियगुहसकलाधिवास गङ्गेन्दुमौलितनया मैल्वाहनस्त श्रीकार्तिकेय मम देहिकरावलम्बम् आपद्विनाशककुमारकचारुमूर्ते तापत्रयान्तकदयापरतारकारे आर्ताभयप्रदगुणत्रय श्रीकार्तिकेय मम देहि करावलम्बम् वल्लीपते सुकृतदायकपुण्यमूर्ते स्वर्लोकनाथपरिसेवितशम्भुसूनो त्रैलोक्यनायकषढाननभूतपाद श्रीकार्तिकेय मम देहि करावलम्बम् ज्ञानस्वरूपसकलात्मकवेदवेद्या ज्ञानप्रियाखिलदुरन्तमहावनघ्ने दीनवनप्रियनिरमयधानसिन्धो श्रीकार्तिकेय करावलम्बम् इति श्रीकार्त्तिकेयकरावलम्बस्तोत्रम् श्रीकार्तिकेयाष्टकम् श्री श्री अगस्त्य उवाच नमोऽस्तु बृन्दारकबृन्दवन्द्यपादारविन्दाय सुधाकराय षडाननायामितविक्रमाय गौरी हृदानन्दसमुद्भवाय नमोऽस्तु तुभ्यम् प्रणतार्तिहन्त्रे कत्रे समस्तस्य मनोरथानाम् दात्रे रथानाम् परतारकस्य हन्त्रे प्रचण्डासुरतारकस्य अमूर्तामूर्ताय सहस्रमूर्तये गुणाय गण्याय परात्पराय आपारपाराय परापराय नमोऽस्तु तुभ्यम् शिखिवाहनाय नमोऽस्तु ते ब्रह्मविदाम्बराय दिगम्बरायम्बरसंस्थिताय हिरण्यवर्णाय हिरण्यबाहवे नमो हिरण्याय हिरण्यरेतसे तपःस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय सदा कुमाराय हिमारमारिणे तृणीकृतैश्वर्यविरागिणे नमः नमोऽस्तु तुभ्यम् शरजन्मने विभो प्रभातसूर्यारुणदन्तपङ्क्तये बालाय चाबालपराक्रमाय षाण्मातुरायालमनातुराय मेढष्टमायोत्तरमेढुषे नमो नमो गणानां पतये गणाय नमोऽस्तु ते जन्मजरातिगाय नमो, जन्म नमो विशाखाय सुशक्तिपाणये सर्वस्य नाथस्य कुमारकाय स्वाहेय स्वाहेयगाङ्गेय च कार्तिकेय शैवेय तुभ्यं सततम् नमोऽस्तु इति श्रीस्कान्देमहापुराणे काशीखण्डे पञ्चविंशतितमोऽध्याये श्रीकार्त्तिकेयाष्टकम्